अथ पञ्चमः सर्गः। सर्वा पूर्वमियं येषामासीत् कृत्स्ना वसुन्धरा प्रजापतिमुपादाय नृपाणाम् जयशालिनाम्। येषाम् ससगरो नाम सागरो येन खानितः षष्टिपुत्रसहस्राणि यं यान्तम् पर्यवारयन्। इक्ष्वाकूणामिदम् तेषाम् राज्ञाम् वंशे महात्मनाम् महदुत्पन्नमाख्यानम् रामायणमिति श्रुतम्। तदिदम् वर्तयिष्यावः सर्वम् निखिलमादितः। धर्मकामार्थसहितम् श्रोतव्यमनसूयता। कोशलो नाम मुदितस्फीतो जनपदो महान् निविष्टः सरयूतीरे प्रभूतधनधान्यवान्। अयोध्या नाम नगरी तत्रासील्लोकविश्रुता। मनुनामानवेन्द्रेण या पुरी निर्मिता स्वयम्। आयता दश च द्वे च योजनानि महापुरी। श्रीमती त्रीणि विस्तीर्णा सुविभक्तमहापथा। राजमार्गेण महता सुविभक्तेन शोभिता। मुक्तपुष्पावकीर्णेन जलसिक्तेन नित्यशः। ताम् तु राजा दशरथो महाराष्ट्रविवर्धनः पुरीमावासयामास दिवि देवपतिर्यथा। कपाटतोरणवतीम् सुविभक्तान्तरापणाम् सर्वयन्त्रायुधवतीमुषिताम् सर्वशिल्पिभिः। सूतमागधसम्बाधाम् श्रीमतीमतुलप्रभाम् उच्चाट्टालध्वजवतीम् शतघ्नीशतसङ्कुलाम् वधूनाटकसङ्घैश्च संयुक्ताम् सर्वतः पुरीम्। उद्यानाम् रवणोपेताम् महतीम् सालमेखलाम् दुर्गगम्भीरपरिखाम् दुर्गामन्यैर्दुरासदाम् वाजिवारणसम्पूर्णाम् गोभिरुष्ट्रैः खरैस्तथा सामन्तराजसङ्घैश्च बलिकर्मभिरावृता। नानादेशनिवासैश्च वणिग्भिरुपशोभिता। प्रासादैरत्नविकृतैः पर्वतैरिव शोभिता। कूटागारैश्च सम्पूर्णामिन्द्रस्येवामरावती। चित्रामष्टापदाकाराम् वरनारीगणायुताम् सर्वरत्नसमाकीर्णाम् विमानगृहशोभिताम् ग्रहगाढामविच्छिद्राम् समभूमौ निवेशिताम् शालितण्डुलसम्पूर्णामिक्षुकाण्डरसोदकाम् दुन्दुभीभिर्मृदङ्गैश्च वीणाभिः पणवैस्तथा नादिताम् भृशमत्यर्थम् पृथिव्याम् तामनुत्तमाम् विमानमिव सिद्धानाम् तपसाधिगतम् दिवि। सुनिवेशितवेश्माम् ताम् नरोत्तमसमावृताम् ये च बाणैर्न विध्यन्ति विविक्तमपरापरम् शब्दवेद्यम् च विततम् लघुहस्ता विशारदाः। सिंहव्याघ्रवराहाणाम् मत्तानाम् नदताम् वने हन्तारो निशितैः शस्त्रैर्बलाद्बाहुबलैरपि तादृशानाम् सहस्रैस्तामभिपूर्णाम् महारथैः। पुरीमावासयामास राजा दशरथस्तदा तामग्निमद्भिर्गुणवद्भिरावृतान् द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरतैर्महात्मभिर्महर्षिकल्पैर्ऋषिभिश्च केवलैः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चमः सर्गः।